भगवते वासुदेवाय। मैत्रेय उवाच मनोस्तु शतरूपायान् तिस्रः कन्याश्च जज्ञिरे आकोतिर्देवहूतिश्च प्रसूतिरिति विश्रुताः। आकोतिं रुचये प्रादादपि भ्रातृमतीन्द्रिपः पुत्रिका धर्ममाश्रित्य शतरूपानुमोदितः। प्रजापतिः स भगवान् रुचिस्तस्यामजीजनत् मिथुनं ब्रह्मवर्चस्वी परमेण समाधिना। यस्तयोः पुरुषः साक्षाद्विष्णुर्यज्ञस्वरोपधृक् या स्त्री सा दक्षिणा भूतेरंशभूतानपायिनी। आनिन्ये स्वगृहं पुत्र्याः पुत्रं विततरोचिषं स्वायम्भुवो मुदा युक्तो रुचिर्जग्राह दक्षिणाम्। तां कामयानां भगवानुवाह यजुषां पतिः तुष्टायान्तोषमापन्नो जनयद्वादशात्मजान्। तोषप्रतोषः सन्तोषो भद्रः शान्तिरिडस्पतिः इद्मः कविर्विभुस्वह्नः सुदेवो रोचनोद्विषट्। तुषिता नाम ते देवा आसन् स्वायम्भुवान्तरे मरीचिमिश्रा ऋषयो यज्ञः सुरगणेश्वरः। प्रियव्रतोत्तानपादौ मनुपुत्रौ महौजसौ तत्पुत्रपौत्रनप्त्रेणामनुवृत्तं तदन्तरम्। देवहूतिमदात्तातकर्दमायात्मजां मनुः तत्सम्बन्धिः श्रुतप्रायं भवता गदतो मम। दक्षाय ब्रह्मपुत्राय प्रसूतिं भगवान् मनुः प्रायच्छद्यत्कृतः सर्गस्त्रिलोक्यां विततो महान्। याः कर्दमसुताः प्रोक्ता नवब्रह्मर्षिपत्नयः तासां प्रसूतिप्रसवं प्रोच्यमानं निबोध मे। पत्नीमरीचेस्तु कला सुषुवे कर्दमात्मजा कश्यपं पूर्णिमानञ्च ययोरापूरितं जगत्। पूर्णिमासूतविरजं विश्वगञ्च परन्तप देवकुल्यां हरेः पादशौचाद्याभूत्सरिद्दिवः। अत्रेः पत्न्यनसूयात्रीं जज्ञे सुयशसः सुतान् दत्तं दुर्वाससं सोममात्मेश ब्रह्मसम्भवान्। विदुर उवाच अत्रेर्गृहे सुरश्रेष्ठा स्थित्युत्पत्यन्तहेतवः किञ्चिच्चिकीर्षवो जाता ये तदाख्याहि मे गुरो। मैत्रेय उवाच ब्रह्मणा नोदितः सृष्टावत्रिर्ब्रह्मविदाम्बरः सह पत्न्या यया वृक्षं कुलाद्रिं तपसि स्थितः। तस्मिन् प्रसूनस्तबकपलाशाशोककानने वार्भिस्रवद्भिरुद्घुष्टे निर्विन्ध्यायाः समन्ततः। प्राणायामेन संयम्य मनोवर्षशतं मुनिः अतिष्ठदेकपादेन निर्द्वन्द्वो निलभोजनः। शरणं तं प्रपद्येऽहं य एव जगदीश्वरः प्रजामात्मसमां मह्यं प्रयच्छत्विति चिन्तयन्। तप्यमानं त्रिभुवनं प्राणायामैधसाग्निना निर्गतेन मुनेर्मूर्ध्नः समीक्ष्य प्रभवस्त्रयः। अप्सरो मुनिगन्धर्वसिद्धविद्याधरो रगैः वितायमान यशसस्तदाश्रमपदं ययुः। तत्प्रादुर्भावसंयोगविद्योतितमना मुनिः उत्तिष्ठन्नेकपादेन ददर्श विबुधर्षभान्। प्रणम्य दण्डवद्भूमावुपतस्थेर्हणाञ्जलिः वृषहंससुपर्णस्थान् स्वैः स्वैश्चिह्नैश्च चिह्नितान्। कृपावलोकेन हसद्वदनेनोपलम्भितान् तद्रोचिषा प्रतिहते निमील्य मुनिरक्षिणी। चेतस्तत्प्रवणं युञ्जन्नस्तावीत् संहताञ्जलिः श्लक्ष्णया सूक्तया वाचा सर्वलोकगरीयसः। अत्रिरुवाच
विश्वोद्भवस्थितिलयेषु विभज्यमानैर्मायागुणैरनुयुगं विगृहीतदेहाः ते ब्रह्मविष्णुगिरिशाः प्रणतोऽस्म्यहं वस्तेभ्यः क एव भवतां म इहोपहूतः एको मयेह भगवान् विबुधप्रधानश्चित्तीकृतप्रजननाय कथन्नु यूयम् अत्रागतास्तनुभृतां मनसोऽपि दूराद्ब्रूत प्रसीदत महानिह विस्मयो मे मैत्रेय उवाच इति तस्य वचः श्रुत्वा त्रयस्ते विबुधऋषभाः प्रत्याहुश्लक्ष्णया वाचा प्रहस्यतमृषिं प्रभो देवा ऊचुः यथा कृतस्ते सङ्कल्पो भाव्यन्ते नैव नान्यथा सत्सङ्कल्पस्य ते ब्रह्मन् यद्वै ध्यायति ते वयम् अथास्मदंशभूतास्ते आत्मजालोकविश्रुताः भवितारोऽङ्गभद्रन्ते विस्रप्स्यन्ति च तेजसः एवं कामवरं दत्त्वा प्रतिजग्मुः सुरेश्वराः सभाजितास्तयोः सम्यग् दम्पत्योर्मिषतोस्ततः सोमोऽभूद्ब्रह्मणोऽंशेन दत्तो विष्णोस्तु योगवित् दुर्वासाः शङ्करस्यांशो निबोधाङ्गिरसः प्रजाः श्रद्धा त्वङ्गिरसः पत्नी चतस्रोऽसूतकन्यकाः सिनीवाली कुहूराका चतुर्थ्यनुमतिस्तथा तत्पुत्रावपरावास्ताङ्ख्यातौ स्वारोचिषेऽन्तरे उतथ्यो भगवान् साक्षात् ब्रह्मिष्ठश्च बृहस्पतिः पुलस्त्यो जनयत्पत्न्यामगस्त्यं च हविर्भुवि सोऽन्यजन्मनि दह्राग्निर्विश्रवाश्च महातपाः तस्य यक्षपतिर्देवः कुबेरस्पिडविडासुतः रावणः कुम्भकर्णश्च तथान्यस्यां विभीषणः पुलहस्य गतिर्भार्या त्रीनसूतसती सुतान् कर्मश्रेष्ठं वरीयां संसहिष्णुं च महामते क्रतोरपि क्रिया भार्या वालखिल्या न सूयत ऋषीन् 60 ज्वलतो ब्रह्मतेजसा ऊर्जायाञ्जज्ञिरे पुत्रा वसिष्ठस्य परन्तप चित्रकेतुप्रधानास्ते 7 ब्रह्मर्षयो मलाः चित्रकेतुः सुरोचिश्च विरजामित्र एव च उल्बणो वसुभृद्यानोऽद्युमान् शक्त्यादयो परे चित्तिस्त्वथर्वणः पत्नी लेभे पुत्रं धृतौ रथम् दध्यञ्च मश्वशिरसं भृगोर्वंशन्निबोध मे भृगुः ख्यात्यां महाभागः पत्न्यां पुत्रानजीजनत् धातारं च विधातारं श्रियं च भगवत्परा आयतिं नियतिं चैव सुते मेरुस्तयोरदात् ताभ्यान्तयोरभवतां मृकण्डः प्राण एव च मार्कण्डेयो मृकण्डस्य प्राणाद्वेदशिरामुनिः कविश्च भार्गवो यस्य भगवानुशनासुतः त एते मुनयः क्षत्तर्लोकान् सर्गैरभावयन् एष कर्दमदौहित्रसन्तानः कथितस्तव शृण्वतः श्रद्दधानस्य सद्यः पापहरः परः प्रसूतिं मानवीन् दक्ष उपजयमे ह्यजात्मजः तस्यां ससर्जदुहित्रे 16 त्रयोदशादाद्धर्माय तथैकामग्नये विभुः पितृभ्य एकां युक्तेभ्यो भवाजैकां भवच्छिदे श्रद्धा मैत्री दया शान्तिस्तुष्टिः पुष्टिः क्रियोन्नतिः बुद्धिर्मेधा तितिक्षा ह्रेर्मूर्तिर्धर्मस्य पत्नयः श्रद्धासूतशुभं मैत्री प्रसादमभयं दया शान्तिः सुखं मुदन्तुष्टिस्मयं पुष्टिरसूयत योगं क्रियोन्नतिर्दर्पमर्थं बुद्धिरसूयत मेधा स्मृतिं तितिक्षातु क्षेमं ह्रीः प्रश्रयं सुतं मूर्तिः सर्वगुणोत्पत्तिर्नरनारायणावृषि
ययोर्जन्मन्यदो विश्वमभ्यनन्दत्सु निर्वृतम् मनांसि ककुभो वाताः प्रसेदुःसरितोद्रयः दिव्यवाद्यन्ततूर्याणि पेतुः कुसुमवृष्टयः मुनयस्तुष्टुवुस्तुष्टा जगुर्गन्धर्वकिन्नराः नृत्यन्ति स्म स्त्रियो देव्य आसीत् परममङ्गलम् देवा ब्रह्मादयः सर्वे उपतस्थुरभीष्टवैः देवा ऊचुः यो मायया विरचितं निजयात्मनीदं खेरूपभेदमिव तत्प्रतिचक्षणाय एतेन धर्मसदने ऋषिमूर्तिनाद्य प्रादुश्चकार पुरुषाय नमः परस्मै सोऽयं स्थितिव्यतिकरोपशमाय सृष्टान् सत्त्वेन नः सुरगणाननुमेय तत्त्वः दृश्याददभ्रकरुणेन विलोकनेन यच्छ्रीनिकेतममलं क्षिपतारविन्दम् एवं सुरगणैस्तात भगवन्तावभिष्टुतौ लब्धावलोकैर्ययतुरर्चितौ गन्धमादनम् ताविमौ वै भगवतो हरेरंशाविहागतौ भारव्ययाय च भुवः कृष्णौ यदुकुरोद्वहौ स्वाहाभिमानिनश्चाग्नेरात्मजां स्त्रीनजीजनत् पावकं पवमानं च शुचिं च हुतभोजनम् तेभ्योऽग्नयः समभवन् 40 पञ्च च त एवैकोनपञ्चाशत् साकं पितृपितामहैः वैतानिके कर्मणि यन्नामभिर्ब्रह्मवादिभिः आग्नेय्य इष्टयो यज्ञे निरोप्यन्तेऽग्नयस्तु ते अग्निष्वात्ता बर्हिषदः सौम्याः पितर आज्यपाः साग्नयो नग्नयस्तेषां पत्नी दाक्षायणी स्वधा तेभ्यो दधारकन्ये द्वे वयुनान् धारिणीं स्वधा उभे ते ब्रह्मवादिन्यौ ज्ञानविज्ञानपारगे भवस्य पत्नी तु सती भवन्देवमनुव्रता आत्मनः सदृशं पुत्रं न लेभे गुणशीलतः पितर्यप्रतिरूपे स्वे भवायानागसेरुषा अप्रौढैवात्मनात्मानमजहाद्योगसंयुता इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां चतुर्थस्कन्धे विदुरमैत्रेयसंवादे प्रथमोऽध्यायः। सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द।